श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। श्रीगुरुभ्यो नमः। भारतीय दर्शन व्याख्यान मालायां पूर्वस्मिन् दिने अस्माभिः ब्रह्मस्वरूपविषये व्याख्यानं श्रुतम्। अद्य ब्रह्मस्वरूपम् इतोपि यत् ज्ञातव्यम् अवशिष्टं तत्र प्रविशामः। तत्र सत्यं ज्ञानम् आनन्दः इतीदं त्रयं ब्रह्मणः स्वरूपम् एतदेव स्वरूपलक्षणम् इत्युच्यते। ततः परम् अपरः प्रश्नः तत्र उदेति, यद्यपि सत्यं ज्ञानमनन्तं ब्रह्म इति वाक्यार्थविचारेण ब्रह्म निर्विशेषम् इति प्रतीयते, तथापि उपनिषत्सु बहूनि अन्यानि वाक्यानि सन्ति। क्वचित् ब्रह्मणः सविशेषत्वं वर्ण्यते। अतः संशयो जायते, किं ब्रह्म सविशेषम् उत निर्विशेषम् इति। कुतः एवं संशयः? लोके यावन्तः पदार्थाः प्रतीयन्ते सर्वे सविशेषा एव। घटः, पटः, भौतिकाः पदार्थाः, भूतानि। तत्र जातिः, गुणः, क्रिया, सम्बन्धः इति एतेषां मध्ये यः कश्चन विशेषः अथवा बहवः विशेषाः पदार्थेषु भवन्ति। तत्र लोके किमपि निर्विशेषं वस्तु नैव प्रसिद्धम्। यद्वस्तु वर्तते तत्र कश्चन विशेषः अवश्यं भवति। अत एव सः केनचित् नाम्ना व्यपदिश्यते। तत्र जाति, गुण, क्रिया, सम्बन्धाः शब्दप्रवृत्तिनिमित्तानि इत्युच्यन्ते। यथा घटः इति शब्दः प्रयुज्यते, तत्र घटत्वजातिरस्ति। घटत्वजातिविशिष्टे वस्तुनि घटशब्दः। अनन्तरं नीलो घटः इत्युक्तौ घटे विद्यमानः विशेषः नैल्यम्। पाचकः, पचति इति पाचकः, यस्मिन् पाकक्रिया वर्तते सः पाचकः। अनन्तरं राजपुरुषः इत्युच्यते, राजसम्बन्धी पुरुषः, राजसम्बन्धः तस्मिन् पुरुषे वर्तते। एवञ्च एतेषां शब्द जाति गुण क्रिया सम्बन्धानां पदार्थेषु सत्त्वात् ते सविशेषाः भवन्ति। अत एव तत्तत् शब्दवाच्या भवन्ति। सर्वमपि वस्तु उक्तरीत्या केनचित् नाम्ना अभिधीयते। अभिधेयत्वं सर्वेषु तेषु वर्तते। अत एव प्रमेयत्वमपि वर्तते। प्रमेयत्वम् अभिधेयत्वं वा सर्वत्र वर्तते। अतः ब्रह्मापि सविशेषमेव स्यात् इति शङ्का जायते। पुनश्च यदि इतरेषु दर्शनेषु पश्यामः, सर्वत्रापि साङ्ख्यदर्शनं विहाय अन्यत्र सर्वत्रापि तत्र आत्मा इति वा परमात्मा इति वा ईश्वरः इति वा तस्मिन् अवश्यं सविशेषत्वम् अभ्युपगतम्। अतः वेदान्तदर्शने प्रतिपाद्यं यद् ब्रह्म तदपि सविशेषमेव स्यात्। किञ्च उपनिषत्सु पश्यामः, तत्र बहुत्र ब्रह्मणः अनेकविधानि रूपाणि वर्ण्यन्ते। विशिष्य उपासनप्रकरणे पश्यामः, यथा य एषोऽन्तरादित्ये हिरण्मयः पुरुषो दृश्यते, हिरण्यश्मश्रुः हिरण्यकेशः आपरणकात् सर्व एव सुवर्णः इति श्रूयते। हिरण्मयं रूपं तत्र परमात्मनः वर्णितम्। एवम् अन्यत् श्रुत्यन्तरं स्वीकुर्मश्चेत् अग्निर्मूर्धा चक्षुषी चन्द्रसूर्यौ इत्युच्यते। मूर्धा तस्य अग्निरेव मूर्धा, चक्षुषी चन्द्रसूर्यौ, चन्द्रसूर्यौ चक्षुषी ब्रह्मणः। एवम् अन्यासु श्रुतिषु स्मृतिषु च ब्रह्मणः नानाविधाः आकाराः वर्ण्यन्ते। सर्वकामः, सर्वगन्धः, सर्वरसः। एवञ्च सविशेषत्वं श्रुतिषु स्मृतिषु च श्रूयते ब्रह्मणः इत्यतः
इदमपि ब्रह्मणः सविशेषत्वं गमयति। स्मृतिषु यथा गीतायां बहुत्र सविशेषं रूपं परमात्मनः उपदिष्टं, विशिष्य विश्वरूपाध्याये तत्र तु भगवतः त्रैलोक्यात्मकं विचित्रं महदद्भुतं रूपं दर्शितम्। अतः ब्रह्म सविशेषं भवितुम् अर्हति। किञ्च अन्यदुच्यते, ब्रह्मणः तटस्थलक्षणनिरूपणावसरे इदमुक्तं ब्रह्म जगत्कारणम्। ब्रह्म जगत्कारणम् इत्युक्तौ तत्र उक्तं जगदुपादानं ब्रह्म इति। तर्हि कार्यं हि उपादाने तिष्ठति। प्रपञ्चरूपं कार्यं ब्रह्मणि वर्तते। तर्हि कथं ब्रह्म निर्विशेषं स्यात्? प्रपञ्चः ब्रह्मणि वर्तते। अत एव प्रपञ्चकारणत्वरूपः धर्मोऽपि ब्रह्मणि वर्तते। तस्मात् ब्रह्म सविशेषं भवितुम् अर्हति। अत एव विशिष्य पुराणेषु क्वचित् दर्शने भगवतः अनेकानि रूपाणि वर्ण्यन्ते। एवं सति वेदान्तप्रतिपाद्यं यद् ब्रह्म तत् सविशेषम् उत निर्विशेषम् इति संशये सविशेषम् इति तु पूर्वपक्षः भवति। सिद्धान्तः कः इत्युक्तौ निर्विशेषम्। निर्विशेषत्वमेव ब्रह्मणः स्वरूपं, तदेव पारमार्थिकम्। अत एव अद्वितीयं ब्रह्म, अद्वितीयं सच्चित् सुखात्मकं ब्रह्म। तत्र प्रागुक्ताः केऽपि विशेषाः भवितुं नार्हन्ति। वेदान्तप्रतिपाद्यं ब्रह्म निर्विशेषं। कथमिदम् अवगम्यते इति चेत् तत्र प्रमाणं श्रुतिरेव। यथा कठोपनिषदि श्रूयते अशब्दमस्पर्शमरूपमव्ययं तथा रसं नित्यमगन्धवच्च यत् इति वर्तते। तत्र अशब्दं, शब्दः यस्मिन् नास्ति तदशब्दम्। एवम् अस्पर्शं, स्पर्शः यत्र नास्ति अशब्दम् अस्पर्शम् अरूपं। तथैव अगन्धवत् न गन्धवत् अगन्धवत्। तथा च शब्दस्पर्शादयः ब्रह्मणि न सन्ति इति तत्र निषेधः कृतः। एवमेव तत्र तत्र उपनिषत्सु यथा बृहदारण्यकोपनिषदि तत्र गार्ग्याज्ञवल्क्यसंवादः वर्तते। बृहदारण्यकोपनिषदः तृतीयाध्याये तत्र गार्ग्याज्ञवल्क्यं पृच्छति औपनिषदः पुरुषः कः? उपनिषत् प्रतिपाद्यः पुरुषः परमात्मा सः कः इति तस्य स्वरूपं यदा पृष्टं तदा याज्ञवल्क्यः वदति एतद्वै गार्गिब्राह्मणा अभिवदन्ति इत्युक्त्वा अक्षरनाम्ना तत्र ब्रह्म निर्दिश्य अनन्तरम् अस्थूलमननु अहर्स्वमदीर्घम् इत्येवम् एकं दीर्घं वाक्यं तत्र वर्तते। अस्थूलम् अननु इत्यादि शब्दैः ब्रह्मणि सर्वेपि विशेषाः तत्र निषिद्धाः। सर्वेपि इत्युक्तौ यावन्तः तत्र ब्रह्मणि सम्भाव्यन्ते लोकरीत्या ते सर्वेपि निषिद्धाः। एवमेव निष्कलं निष्क्रियं शान्तं निरवध्यं निरञ्जनम् इति श्रुतिः, श्वेताश्वतरश्रुतिः। निष्कलं कलाः यस्मिन् न सन्ति तद् ब्रह्म निष्कलं निरवयवम्। एवमेव निष्क्रियं निरवध्यम् अवध्यं दोषः रागद्वेषरहितं निरवध्यं निरञ्जनं लेपरहितं निर्लेपम्। एवञ्च बहुत्र उपनिषत्सु ब्रह्मणः निर्विशेषत्वं श्रूयते। तस्मात् ब्रह्म निर्विशेषम्। सविशेषमपि श्रूयते खलु, तथा च उभयं भवतु। ब्रह्म सविशेषमपि निर्विशेषमपि इति कुतः न स्वीक्रियते इति चेत् इदं निर्णेतुमेव भगवान् बादरायणः शारीरकमीमांसाशास्त्रे तृतीयाध्याये द्वितीयपादे एकम् अधिकरणम् आरेभे उभयलिङ्गाधिकरणम् इति तस्य नाम। कुतः तथा नाम? न स्थानतोऽपि परस्योभयलिङ्गं सर्वत्र हि इति तत्र प्रथमं सूत्रम्। अयमेव विषयः तत्र विचार्यते। तत्र सिद्धान्तः उच्यते न स्थानतोऽपि, स्थानम् उपाधिः, उपाधितः अपि ब्रह्मणः अनेकानि रूपाणि भवितुं नार्हन्ति।
एवं वयं क्वचित् वदामः ब्रह्म निर्विशेषं तथापि उपाधितः सविशेषं भवति। तर्हि उभयमपि ब्रह्मणः सिद्धं भवति, निर्विशेषत्वं सविशेषत्वम् इति चेत् यदुपाधितः सिद्धम् औपाधिकम् इत्युच्यते तन्न वास्तवम्। केवलं प्रतीतिबलेन तदस्ति इत्युच्यते, औपाधिकम् इति यद्यदुच्यते तत्सर्वं न वास्तवम् इत्यर्थः। यथा जले गन्धः वर्तते चेत् जलस्य गन्धवत्वम् औपाधिकम्। यथा वा प्रसिद्धम् उदाहरणं भवति लोहितस्फटिकः इति। तत्र स्फटिकस्य स्वच्छत्वात् तस्मिन् न किमपि रूपम्, तथापि जपाकुसुमसान्निध्यात् सः स्फटिकः लोहित इव प्रतीयते, अतः लोहितस्फटिकः इति व्यवहारः। तत्र जपाकुसुमसान्निध्यात् स्फटिकः लोहितो जातः इत्युक्तौ वस्तुगत्या लोहितो न जातः, सः स्वच्छ एव। जपाकुसुमयोगेनापि स्फटिकः लोहितः भवितुं नार्हति, तथापि प्रतीतिम् अनुसृत्य उच्यते लोहितस्फटिकः। तत्र स्फटिकस्य लोहितत्वम् औपाधिकम्, अतः तद्वस्तुस्वरूपं न भवति। तस्मात् उपाधितः अपि परस्य ब्रह्मणः न उभयलिङ्गम् उभयविधं रूपं सविशेषं निर्विशेषं चेति उभयं भवितुं नार्हति इति सूत्रकारेण निर्विशेषत्वमिव सिद्धान्तितम्। तत्र पुनः प्रश्नः भवति, ब्रह्म सर्वत्र उपाधिषु वर्तते, यथा अस्मिन् शरीरे वर्तते, शरीरात् बहिरस्ति, अस्मिन् लोके अस्ति, परलोकेऽप्यस्ति, तत्र तत्र स्थानेषु विद्यमानं ब्रह्म अवश्यं भिद्येत इत्युक्तौ उपाधिषु विद्यमानमपि तद् ब्रह्म चैतन्यं न भिद्यते। तथा प्रतीतिर्जायते, यथा लोके अस्मिन् शरीरे देवदत्तः यज्ञदत्तः, तर्हि देवदत्ते कश्चन आत्मा, एवमेव यज्ञदत्ते कश्चित्, तत्र तत्र जीवे अन्यः अन्यः, अन्यस्मिन् शरीरे अन्यः अन्यः आत्मा वर्तते इति प्रतीयते। वस्तुगत्या तु सर्वस्मिन्नपि शरीरे विद्यमानः आत्मा एक एव। अयमेव वेदान्तसिद्धान्तः। एक एव हि भूतात्मा भूते भूते व्यवस्थितः इत्युच्यते श्रुत्या। एकः एव आत्मा सः, स एव यदा शरीरे तिष्ठति तदा अशरीरस्य, वस्तुगत्या अशरीरस्य ब्रह्मणः शरीरसम्बन्धे सति तदानीं जीवः इत्युच्यते। सशरीरः, अशरीरः सशरीरोऽपि। कठोपनिषदि श्रूयते, अशरीरं शरीरेषु अनवस्थेषु अवस्थितम्। ब्रह्मणः उभयं विशेषणं तत्र उच्यते। अशरीरत्वम् उच्यते, शरीरेषु स्थितम् इति शरीरवत्वमपि उच्यते। तर्हि कोऽर्थः इति चेत् वस्तुगत्या ब्रह्म अशरीरं, तथापि अविद्यादशायां सशरीरं तद्भवति। तस्मात् ब्रह्मणः यदौपाधिकं रूपं तत्तु न वास्तवम्। स्थानभेदादपि ब्रह्म न भिद्यते। अतएव स्थानभेदात् आत्मापि भिन्नः इति भ्रान्तिं विदसितुमेव स्वयं श्रुतिः भेदं निषेधति तत्र तत्र। यथा सयश्चायं पुरुषे यष्टासावादित्ये स एकः। तैत्तिरीयश्रुतिः स यष्ट अस्मिन् पुरुषे अर्थात् कार्यकरणसङ्घाते इह विद्यमानं यच्चैतन्यं यच्च आदित्यमण्डले विद्यमानं चैतन्यं सयष्टायं पुरुषे यष्टासौ आदित्ये स एकः। तत्र आदित्यमण्डलं वा भवतु इदं शरीरं वा उपाधिमात्रं, वस्तुतः उभयत्रापि उपाधौ विद्यमानं ब्रह्म एकमेव। अतएव ब्रह्मणः इदम् एकत्वं बोधयितुं बहुत्र श्रुतिषु आकाशः दृष्टान्तीक्रियते। यथा एक एव आकाशः उपाधियोगात् घटाकाशः मठाकाशः इत्युच्यते। वस्तुगत्या आकाशः एक एव। तत्र कर्णशष्कुल्यवच्छिन्ननभश्रोत्रम् इत्युच्यते। श्रोत्रेन्द्रियं भिद्येत, नभः न भिद्यते। तद्वत् ब्रह्म उपाधितः अनेकं सविशेषं चेदपि
वस्तुगत्या निर्विशेषमेव अयं सिद्धान्तः। तत्र पुनः प्रश्नः क्रियते, ब्रह्मणः रूपबोधकान्यपि वाक्यानि उपनिषत्सु श्रूयन्ते। यदि निर्विशेष वाक्यान्यादाय ब्रह्मणः निर्विशेषत्वमुच्यते तर्हि एवमेव सविशेषवाक्यान्यादाय ब्रह्मणः सविशेषत्वं कुतो नोच्यते? यतः उभयं खलु श्रौतम्, उभयमपि उपनिषत्सु श्रुतं। तदा उच्यते स्वयं सूत्रकार आह अरूपवदेव हि तत्प्रधानत्वात् इति। अस्य कोऽर्थः? सत्यं ब्रह्मणः तत्र तत्र रूपं वा अन्यो वा विशेषः श्रूयते, एवं निर्विशेषत्वमपि श्रूयते। अनयोर्मध्ये परस्परं विरोधात् उभयमपि अभ्युपगन्तुं न शक्यते। तर्हि किं वक्तव्यम्? एकं कल्पितम् अपरं वास्तवम् इति वक्तव्यम्। अत एव वेदान्तशास्त्रे उच्यते, यद्यपि विरुद्धधर्मयोः एकत्र अवस्थानं न भवति तथापि भिन्नसत्ताकयोर्भवति इत्युच्यते। भिन्नसत्ताकयोः विरुद्धयोरपि अवस्थानं भवति। यथा शुक्तौ रजतं प्रतीयते इति इदं स्थलं प्रसिद्धं। तत्र शुक्तौ किं रजतं वर्तते उत रजताभावः इति चेत् शुक्तौ रजताभाव एव वास्तवः। तथापि तस्यापि रजतस्यापि काचित् सत्ता वर्तते, सा एव सत्ता प्रातिभासिकी सत्ता इत्युच्यते। एवञ्च शुक्तौ किमस्ति तर्हि रजतं वा रजताभावो वा इति चेत् परस्परं विरोधात् द्वयस्यापि अभावे असम्भवे उभयमप्यस्ति इत्युच्यते। तत्र रजतस्य प्रातिभासिकत्वं, प्रातिभासिकी सत्ता, रजताभावस्य पारमार्थिकी सत्ता। अतः उभयं भवितुमर्हति। एकं कल्पितम् अपरं वास्तवम्। रजतं कल्पितं, रजताभावः वास्तवः। तद्वत् ब्रह्मण्यपि विशेषः श्रूयते श्रुतिषु, तदानीं विशेषबोधकानां तेषां वाक्यानां तात्पर्यं कुत्र इति विचारणीयम्। निर्विशेषवाक्यानि सन्ति, सविशेषवाक्यानि सन्ति, उभयं स्वीकर्तुं न शक्यते। तर्हि कः अत्र निर्णयः इत्युक्तौ एकः प्रसिद्धः न्यायः भवति, यत्परशब्दः स शब्दार्थः इति। अस्य अर्थः कः? यस्मिन् अर्थे वाक्यस्य तात्पर्यं वर्तते स एव वाक्यार्थः। यथा इदानीं विषं भुङ्क्ष्व इत्युच्यते, अन्नं भुङ्क्ष्व इत्यपि उच्यते, विषं भुङ्क्ष्व इत्यपि उच्यते, प्रकरणभेदात्। तत्र तु अन्नं भुङ्क्ष्व इत्युक्तौ अन्नभक्षणे एव तात्पर्यं, किन्तु विषं भुङ्क्ष्व इत्यत्र तु शत्रुग्रहनिवृत्तौ तात्पर्यम्। अतः सर्वत्रापि यद् श्रूयते सः वाच्यार्थ एव वाक्यार्थो न भवति, तात्पर्यार्थः एव वाक्यार्थः। अत एव उपनिषदाम् अर्थः अद्वितीयं ब्रह्म इति कुतः उच्यते? तात्पर्यविषयभूतं तत् अद्वितीयं ब्रह्म। एवञ्च उपासनप्रकरणे ब्रह्मणः आकारः श्रूयते, रूपं श्रूयते, तथापि तेषां वाक्यानां ब्रह्मणः रूपवत्वे तात्पर्यं नास्ति, किन्तु उपासनविधौ तात्पर्यम्। तत्र ब्रह्मज्ञाने असमर्थाः ये उत्तमाधिकारिणो न भवन्ति तेषां चित्तैकाग्र्य सम्पादनार्थं श्रुतौ अनेके उपायाः प्रदर्शिताः। तत्र अयमपि कश्चन उपायः वर्तते, उपासनम्। उपासनञ्च कांश्चित् गुणान् अपेक्षते। निर्गुणस्य निर्विशेषस्य वा उपासना असम्भवात्। यदा उपासनं कर्तव्यं तदा उपास्ये वस्तुनि केचन विशेषाः वक्तव्याः, तदा तद्गुणविशिष्टतया तदुपास्यते, फलमपि तादृशमेव भवति। यथा क्रतुरस्मिन् लोके भवति तथेतः प्रेत्य भवति इति श्रुतिः। एवञ्च उपासनार्थं निर्गुणेऽपि ब्रह्मणि गुणाः कल्प्यन्ते। वस्तुतः ब्रह्म निर्गुणं, तथापि उपासनायाम् अपेक्षितानां गुणानाम् आरोपात् ब्रह्म सगुणम्। अतः अत्र
गुणशब्देन किं ग्राह्यमिति चेत् सर्वविधः गुणः ग्राह्यः। सर्वविधो नाम सत्त्वरजस्तमो गुणाः ते न सन्ति। तत्र सत्त्वरजस्तमो गुणात्मिका माया ते गुणाः ब्रह्मणि न सन्ति। एवमेव अन्ये यावन्तो गुणाः तत्तच्छास्त्रप्रसिद्धाः यथा रूपरसगन्धस्पर्शप्रभृतयः सर्वेपि गुणाः इह अभिप्रेताः ते सर्वेपि गुणाः ब्रह्मणि न सन्ति। अतः ब्रह्म निर्गुणम् उपासनार्थं तस्मिन् ब्रह्मणि उक्तरीत्या हिरण्मयत्वादिकं पूर्वं प्रदर्शितम् एकस्मिन् वाक्ये तत्सर्वम् उपासनार्थं ब्रह्मणि कल्पितम्। तर्हि श्रुतेः तात्पर्यं कुत्र इत्युक्तौ ब्रह्मणः हिरण्मयत्वप्रतिपादने न, किन्तु हिरण्मयत्वादिविशिष्टतया ब्रह्म उपास्यम् इति उपासनविधौ तात्पर्यम्। इयं सविशेषवाक्यानां गतिः। निर्विशेषवाक्यानि कीदृशानि भवन्ति इति विचार्यमाणे निर्विशेषवाक्यानि तु तेषां स्वार्थे एव तात्पर्यं वर्तते, न तु अन्यस्मिन् अर्थे। अशब्दम् अस्पर्शम् इत्यादि यानि वाक्यानि प्रागुक्तानि तानि किमर्थं प्रवृत्तानि इत्युक्तौ ब्रह्मस्वरूपप्रतिपादनाय। अत एव ब्रह्मस्वरूपे एव तेषां तात्पर्यम्। इदानीं किं जातम्? एकत्र ब्रह्मणः रूपं श्रूयते, अपरत्र रूपाभावः श्रूयते। अनयोर्मध्ये किं वाक्यं बलीयः इत्युक्तौ तत्परातत्परवाक्ययोर्मध्ये तत्परं वाक्यं बलीयः। परस्परविरुद्धार्थस्य प्रतीतौ यस्मिन् अर्थे वाक्यस्य तात्पर्यं वर्तते, अर्थात् यस्य वाक्यस्य तस्मिन् अर्थे तात्पर्यं वर्तते तत् इतरवाक्यापेक्षया प्रबलम्। अयमेव मुख्यो हेतुः। निर्विशेषत्वमेव कुतः ग्राह्यम् इत्यत्र अयमेव हेतुः यत् निर्विशेषत्वबोधकवाक्यानां स्वार्थे तात्पर्यं वर्तते। रूपबोधकानां वाक्यानां तु स्वार्थे तात्पर्यं नास्ति। उपासनविधानार्थं तानि वाक्यानि प्रवृत्तानि। अतः अरूपवदेव हि तत्प्रधानत्वात् इति सूत्रकारेण एतदर्थं प्रणीतं सूत्रम्। एवं उपनिषत्सु दृश्यमाने बहुधा निर्विशेषपराणि वाक्यानि श्रूयन्ते। तत्र यत् स्वरूपलक्षणकाले उक्तं तत्तु स्वरूपमेव भवति। एवञ्च ब्रह्मणः प्रतिपादनं शास्त्रे द्वेधा क्रियते, विधिमुखेन प्रतिषेधमुखेन इति। अस्य कोऽर्थः? ब्रह्मस्वरूपबोधनं सत्यं ज्ञानमनन्तं ब्रह्म इत्यादि तत्तु विधिमुखेन बोधनं। निषेधमुखेन बोधनं नाम ब्रह्मणि आरोपितानां विशेषाणां निराकरणेन ब्रह्मबोधनम्। आरोपितविशेषनिराकरणे ब्रह्मबोधनं कथं भवति इत्युक्तौ यदा अधिष्ठाने आरोपिताः निषिद्धाः भवन्ति तदा आरोप्यस्य अथवा आरोपितस्य मिथ्यात्वेपि अधिष्ठानं तु सत्यं भवति। यथा शुक्तिः कथं बोध्यते? शुक्तो रजतभ्रमकाले शुक्तिः एवं बोध्यते, नेदं रजतं किन्तु शुक्तिरेव। एवं तत्र रजताभावः बोध्यते इत्युक्तौ तेन किं बोधितं भवति? वस्तुगत्या शुक्तिस्वरूपमेव बोधितं भवति। आरोपितानां निराकरणे अधिष्ठानस्य वास्तवं स्वरूपम् उक्तम्। तस्मात् ब्रह्मणि आरोपितानां निषेधे क्रियमाणे तेषाम् आरोपाणाम् अधिष्ठानं यद्वर्तते तदेव निर्विशेषम् अधिष्ठानं बोधितं भवति। पूर्वस्मिन् दिने यदुक्तम् अनन्तमिति तत्रापि तथैव। अनन्तमित्यस्य कोऽर्थः? लौकिकेषु वस्तुषु परिच्छेदस्य अन्तस्य सत्त्वात् ब्रह्मणः अपि अन्तवत्वं प्राप्तं तन्निवर्तयितुम् उच्यते अनन्तम्। एवमेव अशब्दम् अस्पर्शम्। एवम् इमानि वाक्यानि किं कुर्वन्ति? आरोपितविशेषनिराकरणेन ब्रह्म बोधयन्ति। एवञ्च विधिमुखेन प्रतिषेधमुखेन च इदं ब्रह्मबोधनम्। उपासनवाक्यानि तु तानि ब्रह्मस्वरूपं न बोधयन्ति। सः कश्चन उपायः। अत एव किं परं ब्रह्म इति चेत् निर्विशेषं परं ब्रह्म। परं ब्रह्म
निर्विशेषमेव। तर्हि सविशेषं रूपं श्रुतिषु कुतः वर्ण्यते? यतः निर्विशेषं परं ब्रह्म अवगन्तुं न शक्यते, तस्मात् सविशेषं रूपं वर्ण्यते। तत्र कल्पतरुकाराः एवं श्लोकद्वयं वदन्ति, तत् प्रसिद्धमस्ति। निर्विशेषं परं ब्रह्म साक्षात्कर्तुमनीश्वराः ये मंदाः तेऽनुकम्प्यन्ते सविशेषनिरूपणैः। वशीकृते मनस्येषां सगुणब्रह्मशीलनात् तदेवाविर्भवेत् सम्यक् अपेतोपाधिकल्पनम्। अस्य कोऽर्थः? निर्विशेषमेव परं ब्रह्म, अयं सिद्धान्तः। किन्तु तत् साक्षात्कर्तुं ये अनीश्वराः असमर्थाः। कुतः? निर्विशेषस्य ग्रहणं न सुलभम्। निर्विशेषं कथं वा गृह्यते लौकिकैः? यद्यत् स्थूलं तदेव गृह्यते। स्थूलत्वं यत्र न्यूनं, सूक्ष्मत्वम् आरब्धं तत्र बुद्धिः न प्रसरति। अत एव लोके पृथिवी सर्वैः ज्ञायते, आपः ज्ञायन्ते, तेजः अपि ज्ञायते, किन्तु वायुः इति यदा आगतम्, इतराणि भूतानि यथा ज्ञातानि भवन्ति न तथा वायुर्ज्ञायते। तत्र कारणं किम् इति चेत् तत्र गुणाधिक्यम्। पृथिवी इति यदा उच्यते तत्र शब्दस्पर्श रूपरसगन्धाः भवन्ति। अप्सु गन्धं विहाय शब्दस्पर्श रूपरसाः। अनन्तरं तेजसि तत्र शब्दस्पर्श रूपाणि। वायौ यदा आगच्छामः तदा तु तत्र शब्दः स्पर्शः द्वयमेव, रूपमपि नास्ति। अतः अत्र सूक्ष्मत्वस्य आधिक्यात्, अर्थात् प्रागुक्तगुणानाम् इह अभावात् वायुः प्रत्यक्षेण न गृह्यते, अनुमानं तत्र वक्तव्यं। किन्तु तथापि ज्ञायते तत्। कुतः? तत्र स्पर्शेण वायुरनिमीयते। स्पर्शेन कंपेन वा वायुः अनिमीयते। अतः वायोः अस्तित्वं ज्ञातुं शक्यं। किन्तु आकाशः इति यदा वदामः तत्र इतोपि अवगमनं दुष्करम्। कारणं किं? तत्र एक एव गुणः, शब्दः। अतः आकाशोऽपि अनुमानेन अनुमातव्यः भवति। यतः इतरेषु भूतेषु शब्द इति गुणस्य अभावात्, न्यायरीत्या उच्यते, वस्तुगत्या वेदान्ते तु इतरेषु अपि भूतेषु शब्दः अस्त्येव, किन्तु न्यायरीत्या यदा उच्यते तदानीं तु इतरेषु भूतेषु शब्दस्य अभावात् शब्दगुणकत्वेन किञ्चित् द्रव्यं भवेदेव, तच्च द्रव्यम् आकाशम् इत्येवं साधयन्ति। अत एव अत्र विप्रतिपत्तिर्भवति चार्वाकाणां, ते तु आकाशं नाङ्गीकुर्वन्ति। इदं किमर्थमुक्तम् इति चेत् गुणाः यदा न्यूनाः भवन्ति तदा तत्र अवगमनं दुष्करम्। अत एव तत् सूक्ष्मम्। एवं सति आकाशे तु एको वा गुणः वर्तते, यस्मिन् एकोऽपि गुणः नास्ति, शब्दस्पर्शरूपरसगन्धाः नैव सन्ति, तस्य ब्रह्मणः सूक्ष्मत्वं किमु वक्तव्यम्? एवञ्च एतद्यद् ब्रह्म वर्तते निर्गुणम्, एतत्तु जनैः निर्विशेषमिदं परं ब्रह्म साक्षात् कर्तुं न शक्यते। अतः किं कर्तव्यम् इदानीं? ब्रह्म बोधनीयमस्ति, किन्तु बोद्धुं न शक्यते। तर्हि किं कुर्मः? उपायान्तरं स्वीकृत्य बोधनं कर्तव्यम्। ये मन्दास्त्येनुकम्प्यन्ते सविशेषनिरूपणैः, ये असमर्थाः सन्ति तेषां कृते एव ब्रह्मणः सविशेषत्वं बोध्यते। सविशेषत्वं बोध्यते चेत् किम् अवगम्यते? चेत् सत्यम् अवगम्यते। तदानीमपि नावगम्यते, तत्रापि क्लेशः, स अन्यो विषयः। किन्तु निर्विशेषापेक्षया सविशेषं वस्तु बुद्धौ प्रविशति। तस्मात् सविशेषनिरूपणैः मन्दाः, मन्दाः इत्युक्तौ वयं सर्वेपि ये उत्तमाधिकारिणः इत्युच्यन्ते। कश्चित् धीरः प्रत्यगात्मानमैक्षत् इति श्रुतिः यम् उत्तमं पुरुषं निर्दिशति तमेकं विहाय अन्ये सर्वेपि मन्दा एव।
तस्मादेव सविशेष निरूपणम् अधिकं दृश्यते शास्त्रे। अस्तु तेन किम् इति चेत् सविशेष निरूपणे कृते सति तदा वशीकृते मनस्येषां सगुण ब्रह्मशीलनात्। सगुणे ब्रह्मणि यदा मनः स्थापितं तत्रापि काठिन्यं वर्तते एव, कुत्रापि मनसः स्थापनं न सुलभं, तथापि सगुणे कथञ्चित् स्थापयितुं शक्यं स्थापितं च अनन्तरं यदा उक्तरीत्या चित्तैकाग्र्यं सम्पादितं वशीकृते मनस्येषां सगुण ब्रह्मशीलनात् तदेवाविर्भवेत् सम्यक् अपेतोपाधिकल्पनं। तदेव ब्रह्म यत् सगुणं भूत्वा पूर्वं बुद्धौ प्रविष्टं तदेव सर्वान् अपि विशेषान् विहाय केवलं निर्विशेषं सत् बुद्धिगोचरो भवति। यत् पूर्वं सविशेषतया बुद्धौ प्रविष्टं तदेव अन्ते तादृशी योग्यता यदा आगता तदा निर्विशेषमेव बुद्धौ प्रकाशते। एवञ्च अस्य निर्विशेषस्य ब्रह्मणः बोधनाय अन्ये उपायाः, अर्थात् ब्रह्म सविशेषं रूपं वर्तते, तत्र सर्वविधाः रसाः सन्ति, गन्धाः सन्ति, त्रैलोक्यात्मकं रूपं वर्तते। एवमेव श्रुतौ बहुविधम् अग्निर्मूर्धा इत्यादिकं पूर्वमुक्तं। द्विलोकः एव तस्य मूर्धा, तस्य वा एतस्यात्मनो वैश्वानरस्य मूर्धैव सुतेजाः इति क्वचित् वर्ण्यते। एतत् सर्वं कुतः इति चेत् मनसः सगुणे वस्तुनि चित्तैकाग्र्यं यदा सगुणे वस्तुनि मनः यदा स्थापितं चित्तैकाग्र्यं यदा सम्पन्नं ततः परं निर्विशेषं ब्रह्म साक्षात्कर्तुं शक्नोति। अतएव उपासनवाक्यानां स्वार्थे तात्पर्यं नास्ति, रूपवत्वमपि न पारमार्थिकम्। अतः निर्विशेषं परं ब्रह्म। तत्र प्रश्नः, ब्रह्म ब्रह्म इति उपनिषत्सु प्रतिपाद्यं ब्रह्म इत्युच्यते, लोकरीत्या तु ब्रह्म विष्णु महेश्वराः इत्युच्यन्ते। तर्हि लोकप्रसिद्धानां ब्रह्म विष्णु महेश्वराणां तेषां किं सविशेषत्वम् अति निर्विशेषत्वम्? लोकसिद्धाः ये ब्रह्म विष्णु महेश्वराः ते किं सविशेषाः उत निर्विशेषाः? ते किं ब्रह्मणो भिन्ना वा अभिन्ना वा? अत्र प्रश्नद्वयमस्ति। ते किं सविशेषाः इति एकः प्रश्नः, ते किम् उक्त सत्यज्ञानानन्दरूप ब्रह्मणः भिन्ना वा अभिन्ना वा? तदा उच्यते अस्य निर्विशेषस्य सच्चिदानन्दात्मकस्य ब्रह्मण एव रूपभेदाः ते भवन्ति, अस्यैव ब्रह्मणः। कथम् इत्युक्तौ यद्यपि निर्गुणं ब्रह्म तथापि मायोपाधिवशात् तत्सगुणं जातं। माया एव ब्रह्मणि बहूनि रूपाणि कल्पयति। अतः उच्यते खलु अघटित घटना पठीयसी माया। तत्र अग्रे मायायाः विषये विस्तरेण वदामः। इयं माया निरूपेपि ब्रह्मणि भेदाभाववत्यपि ब्रह्मणि निर्भेदे ब्रह्मणि तत्र रूपं कल्पयति, भेदञ्च कल्पयति। तदानीं तु तत्र ब्रह्म विष्णु महेश्वराः इति त्रीणि रूपाणि भवन्ति। कथं त्रीणि रूपाणि? यतः मायायां गुणत्रयस्य सत्त्वात्, सत्त्वरजस्तमो गुणात्मिका माया। अतः तदा सत्त्वगुणप्राधान्येन यदा माया ब्रह्मणः उपाधिः तदा सः विष्णुः इत्युच्यते। रजोगुणप्राधान्ये सति ब्रह्मा इत्युच्यते। इदमिह ज्ञातव्यं, ब्रह्मा इत्युक्तौ अर्थः अन्यः। पुल्लिङ्गे विद्यमानः सः शब्दः ब्रह्मा, ब्रह्मा ब्रह्माणौ ब्रह्माणः। वेदान्तप्रतिपाद्यं यद् ब्रह्म परं ब्रह्म, अत्र तु नपुंसकलिङ्गे विद्यमानः ब्रह्मशब्दः। अतः ब्रह्म ब्रह्मा अनयोः भेदः ज्ञातव्यः। तत्र प्रसिद्धमस्तिदं वाक्यं, कोशवाक्यं, वेदस्तत्त्वं तपो ब्रह्म। वेदः तत्त्वं, तदेव वेदान्तप्रतिपाद्यं तत्त्वं। वेदः इत्यस्मिन् अर्थे ब्रह्मशब्दः। वेदः तत्त्वं तपः, तपस्य अपि ब्रह्मशब्दः प्रयुज्यते। अनन्तरं ब्रह्मा इति यदा भवति विप्रः ब्राह्मणः इति वा प्रजापतिः इत्यपि। प्रजापतिः कमलासनः चतुर्मुखः, यः पूर्वमुक्तः रजोगुण
प्राधान्ये सति रजोगुण प्रधान मायोपाधिकं परं ब्रह्म ब्रह्मा प्रजापतिः इत्युच्यते। च ब्रह्मा इत्युक्तौ अन्यः अर्थः, ब्रह्म इत्युक्तौ अन्यः अर्थः। यद्यपि क्वचित् ब्रह्मा इत्यस्मिन् अर्थे तत्रापि क्वचित् ब्रह्म शब्दः प्रयुज्यते, किन्तु न्यूनः सः प्रयोगः। अतएव यथा मुण्डकोपनिषदि शृणुमः ब्रह्मा देवानां प्रथमः सम्बभूव, तत्र ब्रह्मा इति अस्ति। एवञ्च रजोगुणोपाधिक रजोगुण प्रधान मायोपाधिकं ब्रह्म ब्रह्मा प्रजापतिः इत्युच्यते। अनन्तरं तमोगुण प्रधान मायोपाधिकं ब्रह्म महेश्वरः रुद्रः इति वा उच्यते। तथा च एकस्यैव ब्रह्मणः इमे रूपभेदाः, तस्मात् तत्र तु अवश्यं विशेषः भवितुमर्हति। तेषु ब्रह्म विष्णु महेश्वरेषु अवश्यं विविधाः शक्तयः भवन्ति, रूपाणि भवन्ति, किन्तु तेषां मूलं यद्वर्तते परं ब्रह्म, अत्र तु न किमपि रूपं न कोऽपि विशेषः। तस्मादेव अस्मिन् निर्विशेषे ब्रह्मणि वाचः न प्रवर्तन्ते। ब्रह्म वाचाम् अविषयः, केनापि शब्देन ब्रह्म वक्तुं न शक्यते। निर्विशेषत्वम्। अतएव तैत्तिरीयश्रुतिः वदति यतो वाचो निवर्तन्ते अप्राप्य मनसा सह। यतः मनसा सह वाचः अप्राप्य निवर्तन्ते। वाचः अथवा मनः, वाच तत्र वाक् शब्दः इतर इन्द्रिय उपलक्षणार्थः, तथा च इन्द्रियाणि मनः, मनसा सहितानि इन्द्रियाणि, तानि यत् विषयीकर्तुं न शक्नुवन्ति तद् ब्रह्म। यतो वाचो निवर्तन्ते अप्राप्य मनसा सह। इन्द्रियाणि ब्रह्म न विषयीकुर्युः, मनसा विषयीक्रियेत इत्युक्तौ मनः अपि निर्विशेषं ब्रह्म विषयीकर्तुम् असमर्थम्। तस्मात् निर्विशेषत्वादेव ब्रह्म वाचाम् अविषयः, इन्द्रिय अविषयः। तत्र मुण्डकोपनिषदि श्रूयते न चक्षुषा पश्यति इति। न चक्षुषा पश्यति, चक्षुषा एतद् ब्रह्म द्रष्टुं न शक्नोति। नैव वाचा न मनसा प्राप्तुं शक्यो न चक्षुषा इति कठोपनिषदि। कुतः एवं इन्द्रिय अविषयत्वं निर्विशेषत्वात्। तस्मात् ब्रह्म निर्विशेषमेव वाचाम् अविषय एव। तत्र पुनः प्रश्नः स्यात्, इदानीं निर्विशेषत्वे ब्रह्मणि ब्रह्म इति शब्दः प्रयुज्यते न वा? शब्द अविषयः ब्रह्म, तर्हि ब्रह्म इति शब्दः ब्रह्मणि प्रयोक्तव्यो न वा? सत्यं ज्ञानम् इत्यादयः शब्दाः प्रयुज्यन्ते न वा? इति चेत् वस्तुगत्या सत्यादिशब्दैरपि ब्रह्म वाच्यन्न भवति। अर्थात् शक्त्या विधावृत्त्या केनापि शब्देन ब्रह्म बोधयितुम् अशक्तम्। लक्षणया एव ब्रह्म बोधनीयम्। तस्मात् सत्यज्ञानादयोपि शब्दाः ब्रह्म लक्षयन्ति न तु वदन्ति। अविधावृत्त्या अविधेयं ब्रह्म न भवति। कारणं तु इदमेव। एवञ्च ब्रह्म निर्विशेषं प्रमाण अविषयः। तर्हि शास्त्रम् इदानीं तर्हि कथं ब्रह्म बोधयति? ब्रह्म बोधयितुमेव शास्त्रं प्रवृत्तं। शास्त्रं नाम वेदः इति प्रागेव उक्तम्। ब्रह्मबोधनार्थमेव शास्त्रं प्रवृत्तं। ब्रह्म तु वाचाम् अविषयः। तर्हि कथं शास्त्रं ब्रह्म बोधयेत् इत्युक्तौ शास्त्रमपि कथञ्चिदेव बोधयति। कथञ्चिदेव बोधयति। वस्तुगत्या शास्त्रेणापि ब्रह्मबोधनम् अशक्यं, निर्विशेषस्य बोधनम् अशक्यम्। तस्मादेव तत्र केनोपनिषदि श्रूयते न विद्मो न विजानीमो यथैतदनुशिष्यात्। कथं ब्रह्म इदं बोधनीयम्? ब्रह्मणः स्वरूपं यदा बोधनीयं निर्विशेषत्वं वक्तव्यं। निर्विशेषस्य बोधनं कथम्? अतः न विद्मो न विजानीमः यथैतदनुशिष्यात्। यथा अस्य अनुशासनम् उपदेशः कर्तव्यः तन्न विद्मः न विजानीमः इति वदति।
एवञ्च ब्रह्मणः बोधनं वाचा न शक्यते इति कारणादेव मौनेनैव ब्रह्म बोध्यते क्वचित्। बाष्कली बाध्वसंवादः इति क्वचित् श्रुतौ वर्तते। तत्र बाष्कलिः इति शिष्यः, बाध्वः इति गुरुः। यदा सः गुरुं पृच्छति अधीहि भो, अर्थात् ब्रह्म ज्ञापय, ब्रह्म विषयकम् उपदेशं कुरु इति तदा सः प्रार्थयति। तदा गुरुणा किं कृतं? गुरुः मौनेन आसीत्। अतः अयं पुनः पृच्छति, द्वितीयवारं पृच्छति, पुनस्तृतीयवारं पृच्छति। किमर्थं मां योग्याय शिष्याय भवान् ब्रह्म न बोधयति इति पृष्टे सति स वदति, स इत्युक्तौ गुरुः, अहं तु बोधनं कुर्वन्नेव अस्मि, त्वं तु न विजानासि। अर्थात् अहं ब्रह्म बोधयन्नेव अस्मि, अरे कथं बोधयति इत्युक्तौ वाचाम् अविषयत्वात् तूष्णीं भावः एव बोधनम्। तस्मात् शास्त्रमपि कथञ्चिदेव ब्रह्म बोधयति। वस्तुगत्या तु शास्त्रस्यापि ब्रह्म अविषय एव। तर्हि शास्त्रयोनित्वादिति कथं? शास्त्रयोनित्वादिति सूत्रम् उक्तं। तत्र शास्त्रमेव ब्रह्मणि प्रमाणम् इत्युक्तं। शास्त्रं कथं प्रमाणं भवति इत्युक्तौ शास्त्रमपि आरोपित निराकरणेनैव प्रमाणं भवति। शास्त्रम् उक्तरीत्या स्वरूपं यदा बोध्यते तदा अविधया बोधयितुं न शक्यते। अयम् एकः प्रकारः। द्वितीयः प्रकारः कः? आरोपितांश निराकरणेन ब्रह्मबोधनम्। एवञ्च आरोपितांश निराकरणेन शास्त्रेण ब्रह्म बोध्यते। अतः ब्रह्म निर्विशेषमेव। यद्यपि श्रुतिः प्रमाणम् अप्रमाणञ्च, श्रुतेः प्रामाण्यं पारमार्थिकम् इति वेदान्तशास्त्रेण उच्यते, किन्तु व्यवहारभूमौ स्थित्वा उच्यते श्रुतिः प्रमाणम्। अतः निर्विशेषमेव ब्रह्म, तस्य बोधनायैव उपनिषदः प्रवृत्ताः। अत्र इदमपि अस्माभिः ज्ञातव्यम्, इतरासां स्मृतीनां वा पुराणानां वा इतिहासस्य वा सर्वस्यापि मूलं भवन्ति उपनिषदः। तस्मात् पुराणादीनां यदा अर्थः विज्ञातव्यः, मूल अविरोधेन विज्ञातव्यः। मूलविरोधे तु स्मृतेः पुराणस्य वा यत् मूलं तस्यैव विरोधे सति तर्हि पुराणे वा स्मृतौ वा विद्यमानं यद्वाक्यं तस्य अर्थः अन्यथा नेतव्यो भवति, मूलविरोधात्। अतएव मीमांसाशास्त्रे स्मृतीनां प्रामाण्यं कथं स्थाप्यते इत्युक्तौ विरोधे त्वनपेक्षं स्यात् असति ह्यनुमानम् इति। यदा स्मृतयः मूलश्रुतिविरुद्धाः भवन्ति तर्हि तासां स्मृतीनां प्रामाण्यं न स्वीक्रियते। अतः असतिः अनुमानम्। यस्मात् मूलश्रुतिविरोधो नास्ति चेदेव खलु स्मृतिवाक्येन श्रुतेः अनुमानं कर्तव्यं। विरोधः अस्ति चेत् नैव आदर्तव्यम्। तस्मादेव पुराणवाक्यान्याश्रित्य अथवा इतिहासे क्वचित् विद्यमानं वाक्यम् आश्रित्य ब्रह्म सविशेषं सरूपं सगुणम् इत्युच्यते चेत् तत्तु उपनिषद्विरुद्धं भवति। उपनिषदाम् अर्थः कः इत्युक्तौ अशब्दमस्पर्शम् अस्थूलम् अनणु नेह नानास्ति किञ्चन। अस्मिन् ब्रह्मणि ब्रह्म नानात्वेन भासमानः अन्यः कोऽपि विशेषः नास्ति इति अयम् औपनिषदः सिद्धान्तः। तस्मात् एतदविरोधेन स्मृतयः पुराणानि वा अथवा अन्ये ग्रन्थाः वा ते सर्वे व्याख्यातव्याः। मूलन्तु भवन्ति उपनिषदः। औपनिषदं ब्रह्म तत्तु निर्विशेषम्। तदेकमेव ब्रह्म, तदेव सर्वत्रापि वर्तते, सर्वस्मिन् काले अस्ति, सर्वस्मिन् देशे अस्ति, सर्वेषु पुरुषेषु वर्तते। तस्य च त्रिकालेष्वपि बाधो नास्ति। अतः त्रिकाल अबाध्यत्वात् तदेकमेव सत्यं ब्रह्म सत्यं जगन्मिथ्या। अयम् औपनिषदः सिद्धान्तः। अस्तु, एतावता ब्रह्मस्वरूपं
अस्माभिः यथा समयं ज्ञातम् इतोपि सर्वमपि इदं वेदान्तशास्त्रम् अत्रैव एतदर्थमेव प्रवर्तते आत्मैकत्व विद्याप्रतिपत्तये सर्वे वेदान्ता आरभ्यन्ते तर्हि इतरेपि अत्र केचन उपायाः सन्ति अद्वितीयं ब्रह्मबोधनाय तान् सर्वान् वयं क्रमेण पश्यामः अस्तु ये भवन्तः श्रोतारः सर्वेभ्योऽपि शुभं भूयात् इति शम्